वागीशाद्यासु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युस्तं नमामि गजाननम् अद्य अन्तिमः पठः कर्मपद्धतौ अन्तिमः श्लोकः श्लोकं पाठयामि भीमं वनं भवति तस्य पुरं प्रधानं सर्वो जन स्व तस्य कृत्स्ना च भूर्भवति सन्निधिरत्नपूर्णा यस्यास्ति पूर्वसुकृतं विपुलं नरस्य पुनः भीमं वनं भवति तस्य पुरं प्रधानं सर्वो जनस्वजनतामुपयाति तस्य कृत्स्ना च भूर्भवति सन्निधिरत्नूर्णा यस्यास्ति पूर्वसुकृतम् विपुलम् भीमं वनं भवति तस्य पुरं प्रधानं सर्वहा जनहा स्वजनताम उपयाति तस्य कृत्स्ना च भूहु भवति सन्निधि सत निधि सन्निधि रत्न यस्य अस्ति पूर्व सुकृतं विपुलं नरस्य छेदः बहुसुलभः अर्थः

वर्तते बहुलं वर्तते विद्यते तस्य तादृशस्य मनुष्यस्य तस्य जनस्य भीमं वनमपि प्रधानं पुरं भवति इत्युच्यते भयङ्करम् अतिभीषणं वनम् अपि अरण्यम् अपि प्रधानं पुरमिव भवति प्रधानं पुरम् इत्यस्य कोऽर्थः राजधानी देखता है मुखियम मुखियम मुख्य नगरम ही वह तासिया वनम अभी भविष्य दी वने फैसिलिटीज भवन दीवा सौकर्य आर्थम भीषणे अरण्ये वर्तन्ते वा इतिचे नवर्तन्ते ये वा परंतु अस्य मनुष्यस्य विषये किं भवति इति चेत् भीमे वने पि अस्य मनुष्यस्य अस्य मनुष्यस्य पूर्वसुकृतफलेन पूर्वसुकृतसाहाय्येन सौकर्यसाधनानि कथमपि सिद्ध्यन्ति तस्य भावः कथं सिद्ध्यन्ति इति तत, तत्र, तत्र, तत्र कारणं प्रतिपादयितुं न शक्यते

దృష్టం కారణం కిమపి ప్రతిపాదయితుం యత్ర నాస్తి తత్ర పూర్వసుకృత బలేన ఇదం సంజాతం ఇవ వక్తుం అస్మాభిః శక్యతే ఖలు తత్ర పూర్వసుకృతం పూర్వపుణ్యమేవ కారణం वनमपि राजधानीव भवति राजधान्याम् यथा लब्धुं शक्यन्ते तथैव अस्य जनस्य विषये भीमे वने भविष्यति अनन्तरम् तस्य तस्य मनुष्यस्यैव यस्य नरस्य विपुलं पूर्वसुकृतं वर्तते सर्वः जनः स्वजनताम् उपयाति सर्वोपि जनः येन साकम् अस्य व्यवहारः भवति सः सर्वोपि तादृशः जनः सर्वोपि जनः अस्य स्वजनताम् उपयाति स्वजनता इत्यस्य स्वजनः

व्याहरन्ति सर्वहा जनहा स्वजनतां उपयाति अस्य पुरतः मात्रम् सर्वहा अपि सर्गोपि जनहा स्वात्मीयतां प्रकटय प्रकटयति देवभावः स्वजनः स्वजनतां उपयाति तस्य कृत्स्नाजभूः सन्नidhi रत्नपूर्णा भवति तस्या यस्या विपुलम पूर्वसुक्रतम वर्तते तस्या कृत्स्नाच्च भूभू समस्ता ही संपूर्णा यम पृथ्वी सन्निधि रत्नपूर्णा भवति सन्निधि भी च पूर्णा भवति पद्मादि शंखादि निधि भी ही, ही, ही परिपूर्णा अस्य विषये मात्रम् एवं भवति कदाचित् अन्यस्य मनुष्यस्य विषये यत्र समानायां परिस्थित्यां सत्यामपि एकस्य सन्निधिरत्नपूर्णा भवति पृथ्वी परन्तु अन्यस्य

पुण्यं नास्ति इत्यतः एव समानायां परिस्थित्यामपि फलं भिद्यते अस्य फलम् अन्यद् भवति अपरस्य अन्यद्भवति अत्र अपर अदृष्टं पुण्यं पूर्वसुकृतमेव कारणम् इत्येव श्लोकस्यापि अर्थः भावः अस्यां पद्धतौ बहुत्र अयमेव भावः पुनः पुनः प्रतिपादितः कविना अस्तु इदानीं पदानि पश्यामः विपुलं पूर्वसुकृतं पूर्वस्य सुकृतं पूर्वस्य जन्मनः इति अध्याहार्यं तत्र जन्मनः पूर्वस्य सुकृतं पूर्वसुकृतं पूर्वस्य जन्मनः सुकृतं पूर्वसुकृतम् इति भवति रत्नपूर्णा इत्यस्ति समस्तं पदं सन्तश्च ते निधयः सन्निधयः सन्निधयश्च रत्नानि च सन्निधिरत्नानि सन्निधिरत्नैः पूर्णा सन्निधिरत्नपूर्णा इति विग्रहः श्लोकस्यास्य वृत्तं तु वसन्ततिलक विरमामि धन्यवादाः